नमस्ते मित्राणि यशस्वी संस्कृतं वार्तावाहिनी संस्कृतकार्यक्रमाय स्वागतं व्याहरामि मित्राणि इदानीमहम् एकं श्लोकं पठित्वा तस्य श्लोकस्य भावं संस्कृतेन विवृणोमि सावधानचित्तेन वयम् एतं श्लोकं श्रुत्वा भावं च अवगन्तुं प्रयत्नं कुर्याम श्लोकः अयमस्ति यत् विद्यानाम नरस्य रूपमधिकं प्रच्छन्नगुप्तं धनं विद्यानाम नरस्य रूपमधिकं प्रच्छन्नगुप्तं धनं विद्या भोगकरी यशस्सुखकरी विद्या गुरूणां गुरुः विद्या भोगकरी यशस्सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या बन्धुजनो विदेशगमने विद्या परा देवता विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः मित्राणि इदानीं श्लोकस्य भावं वयम् अवगन्तुं प्रयत्नं कुर्याम विद्या नाम विद्या इत्युक्ते नरस्य रूपम् अधिकं रूपं नरस्य अस्ति नरस्य कवचानि कुण्डलानि एतानि निजरूपेण अलङ्काराणि न सन्ति तिलकधानं कुर्मः तद् केवलं पूर्णरूपेण अलङ्कारं भवितुं नार्हति अतः मनुष्याणां सर्वेषामपि विद्या एव निजरूपेण अलङ्काररूपेण भवति विद्या इत्युक्ते ज्ञानमेव अलङ्काररूपेण भवति द्वितीयं वाक्यं वयम् इदानीं परिशीलयेम विद्या प्रच्छन्न गुप्तं धनं विद्या कीदृशं प्रच्छन्नं गुप्तं धनम् अस्माकम् आभ्यन्तरे बुद्धौ हृदये स्थितम् अद्भुतं दिव्यमेकं धनं किमित्युक्ते विद्या एव अस्ति इति अस्य वाक्यस्य अर्थः अस्ति तृतीयं वाक्यं वयम् इदानीं परिशीलयेम विद्या भोगकरी विद्या किं करोति सर्वविधानपि भोगान् ददाति यन्त्रभोगं मन्त्रभोगं तन्त्रभोगं सर्वविधाः भोगाः विद्याः ज्ञानानि च वयं तत्र तावत् अनुभोक्तुं विद्या इत्युक्ते ज्ञानम् अत्यन्तम् आवश्यकं भवति वाहनस्य चालनं द्विचक्रवाहनस्य चालनम् एवमेव बस् यानस्य चालनं रैल्यानस्य चालनं यत्किं वा भवतु चालयितुं तु ज्ञानम् आवश्यकम् इत्युक्ते विद्या आवश्यकी एव विमानं चालयितुं एवम् आकाशयानानि सर्वाण्यपि चालयितुमपि ज्ञानम् आवश्यकम् इत्युक्ते तद् विद्या आवश्यकी एव विना विद्यया मनुष्यः विमानं चालयितुं न शक्नोति एव अतः तद् ज्ञानं प्राप्तव्यम् इति अस्य वाक्यस्य अर्थः अस्ति भोगान् अनुभोक्तुमपि विद्या एव आवश्यकी भवति इति भर्तृहरिः अवदत् इतो भवति एषः सुखकरी विद्या किं ददाति एषः ददाति सुखकरी सर्वेषामपि सुखानां कारणभूता का अस्ति इत्युक्ते विद्या एव विद्या गुरूणां गुरुः विद्या किम् इतो वदति गुरूणाम् अपेक्षया विद्या एव उत्तमा गुरुरूपेण अस्मान् सर्वदापि रक्षति एवमेव विद्या बन्धुजनः विदेशगमने यदि वयं विदेशं गच्छेम तर्हि तत्र विद्या एव अस्मान् रक्षति पालयति पोषयति वर्धयति अस्मान् किं वदामः आर्थिकरूपेण धर्मरूपेण अर्थरूपेण न्यायरूपेण मोक्षरूपेण च अस्मान् रक्षति का इत्युक्ते तत्र विद्या एव अतः विद्या अस्मान् सर्वदापि तत्र रक्षति अग्रे अपि अस्मान् नयति विदेशेषु अपि इति अस्य वाक्यस्य आशयः अस्ति इतो वदति विद्या परा देवता विद्या एव देवता वर्तते अतः उत्तमानि पुस्तकानि वयं पठेम विद्यायाः आर्जनं कुर्याम वयं केवलं मन्दिराणि गत्वा प्रदक्षिणानि कुर्याम तर्हि प्रयोजनं नास्ति वयं सहस्राधिकश्लोकान् सहस्राधिकमन्त्रान् सहस्राधिकस्तोत्रान् सूत्राणि ग्रन्थशास्त्रं रसायनशास्त्रं भौतिकशास्त्रं सर्वाणि अपि शास्त्राणि सम्यक् अधीत्य अध्ययनं कृत्वा अध्यापयामः तर्हि वयं मुक्तिगामिनः मोक्षगामिनः धर्मपरायणाः भवेम केवलं मन्दिरं गच्छेम मन्दिराणि एव प्रदक्षिणानि एव पूजा कर्माणि एव शाश्वतानि न सन्ति विद्या तत्र शाश्वता वर्तते शाश्वतीं विद्यां वयम् समुपार्जयेम विद्यामाध्यमेनैव सङ्घस्य गृहस्य देशस्य च प्रगतिः भवति इति वयं सर्वदापि चिन्तयित्वा संस्कृतभाषा विद्यां वयं सम्यक्तया अधीत्य पठित्वा पाठयित्वा च पुण्यगामिनः भवेम
इतोपि वदति विद्या राजसु पूज्यते सर्वत्रापि कार्यालयेषु राजसभासु गृहेषु समाजे सर्वत्रापि विद्या इव सर्वथा पूज्यते पूजास्थानम् आवहति पूजास्थानम् अस्माकं गौरवं ददाति अतः तादृशीं विद्यां वयं निश्चयेन आर्जयेम न हि धनं विद्या न हि धनं कदापि सर्वदापि तत्र अस्मान् न रक्षति अस्माकं ज्ञानमेव अस्मान् रक्षति अतः विद्याविहीनपशुः यः विद्वान् न भवति यः उत्तमतया वक्ता न भवति कविः न भवति पण्डितः न भवति ऋषिः न भवति विद्यावान् न भवति सः धनवान् भवति चेदपि सुखेन आनन्देन जीवितुं न शक्नोति अतः मित्राणि वयं सर्वे संस्कृतम् अधीत्य संस्कृतसम्भाषणमाध्यमेन दिव्यमेकं लोकं सृष्ट्वा संस्कृतसम्भाषणविद्यां वयं गृहे गृहे वीधौ वीधौ तत्र पाठशालासु कलाशालासु विद्यालयेषु च संस्थाप्य संस्कृतभाषा गुरुशिष्यान् निर्माय पुनः अद्भुतं दिव्यमेकं संस्कृतसम्भाषणलोकं संस्कृतसम्भाषणश्लोकलोकं स्तोत्रलोकं मन्त्रलोकं वेदलोकं वेदाङ्गलोकं योगलोकं संस्कृतसम्भाषणमाध्यमेन योगमपि पाठयित्वा योगविद्याः मन्त्रविद्याः तन्त्रविद्याः श्लोकसङ्गीत आधुनिकविद्याः संस्कृतसम्भाषणमाध्यमेन अधीत्य पुनः संस्कृतसम्भाषणस्य लोकं वयं सृजेम इति उक्त्वा तत्र भवदीयः डॉक्टर राजेन्द्र प्रसादः SSV संस्कृतं न्यूस् च वाहिन्याः सम्पादकः अस्ति वयं संस्कृतसम्भाषणस्य विकासाय SSV संस्कृतं न्यूस् महता रूपेण परिश्रमं करोति अतः मित्राणि भवन्तः सर्वेपि आर्थिकरूपेण साहाय्यं कृत्वा SSV संस्कृतं वाहिनीं तत्र प्रचोदयन्तु प्रोत्साहयन्तु प्रबलयन्तु इति अहं वदामि इदानीं श्लोकमेकं पूर्वैकवारं श्लोकं पठित्वा अहं वाणीतः विरामं स्वीकरोमि विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं विद्या भोगकरी यशस्सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या अपरा देवता विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः धन्यवादः नमस्ते जय श्रीराम जय संस्कृतं जय हे संस्कृत भाषे जय जय हे संस्कृत भाषे।